अथैकोनविंशोऽध्यायः। सूत उवाच महीपतिस्त्वत तत्कर्मगर्ह्यम् विचिन्तयन् आत्मकृतम् सुधुर्मनाः अहो मया नीचमनार्यवत्कृतम् निरागसि ब्रह्मणि गूढतेजसी ध्रुवम् ततो मे कृतदेवहेलनात् दुरत्ययम् व्यसनम् नातिदीर्घात् तदस्तु कामम् त्वघनिष्कृताय मे यथा न कुर्याम् पुनरेव मद्धाम् अद्यैव राज्यम् बलमृद्धकोशम् प्रकोपितब्रह्मकुलानलो मे दहत्वभद्रस्य पुनर्न मे भूत् पापीयसीधीः द्विजदेवगोभ्यः सचिन्तयन्नित्यम् अथाशृणोद्यथा मुनेः सुतोक्तो निर्वृतिस्तक्षकाक्यः ससाधुमेनेन चिरेण तक्षकानलम् प्रसक्तस्य विरक्तिकारणम् अतो विहाये मममुं च लोकम् विमर्शितौ हेयतया पुरस्तात् कृष्णाङ्घ्रिसेवाम् अधिमन्यमान उपाविशत्प्रायममर्त्यनद्याम् या वैलसत् श्रीतुलसी विमिश्र कृष्णाङ्घ्रिरेण्वभ्यधिकाम्बुनेत्री पुनाति लोकान् उभयत्र शेषान् कस्ताम् न सेवेतमरिष्यमाणः इति व्यवच्छिद्य स पाण्डवेयः प्रायोपवेशम् प्रति विष्णुपद्याम्
दध्यौ मुकुन्दाङ्घ्रिमनन्यभावो दध्यौ मुकुन्दाङ्घ्रिमनन्यभावो दध्यौ मुकुन्दाङ्घ्रिमनन्यभावो मुनिव्रतो मुक्तसमस्तसङ्गः मुनिव्रतो मुक्तसमस्तसङ्गः मुनिव्रतो मुक्तसमस्तसङ्गः तत्रोपजग्मुर्भुवनम् पुनानाम् तत्रोपजग्मुर्भुवनम् पुनानाम् तत्रोपजग्मुर्भुवनम् पुनानाम् महानुभावा मुनयः स शिष्याः महानुभावा मुनयः स शिष्याः महानुभावा मुनयः स शिष्याः प्रायेण तीर्थाभिगमापदेशैः प्रायेण तीर्थाभिगमापदेशैः प्रायेण तीर्थाभिगमापदेशैः स्वयं हि तीर्थानि पुनन्ति सन्तः स्वयं हि तीर्थानि पुनन्ति सन्तः स्वयं हि तीर्थानि पुनन्ति सन्तः अत्रिर्वसिष्ठश्च वनः शरद्वान् अत्रिर्वसिष्ठश्च वनः शरद्वान् अत्रिर्वसिष्ठश्च वनः शरद्वान् अरिष्टनेमिर्भृगुरङ्गिराश्च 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 पराशरो गाधिसुतोऽथ राम पराशरो गाधिसुतोऽथ राम पराशरो गाधिसुतोऽथ राम उथत्य इन्द्रप्रमदेद्मवाहौ उथत्य इन्द्रप्रमदेद्मवाहौ उथत्य इन्द्रप्रमदेद्मवाहौ मेधातिथिर्देवल आर्ष्टिशेणो मेधातिथिर्देवल आर्ष्टिशेणो मेधातिथिर्देवल आर्ष्टिशेणो भारद्वाजो गौतमः पिप्पलादः भारद्वाजो गौतमः पिप्पलादः भारद्वाजो गौतमः पिप्पलादः मैत्रेय और्वः कवशः कुम्भयोनिः मैत्रेय और्वः कवशः कुम्भयोनिः मैत्रेय और्वः कवशः कुम्भयोनिः द्वैपायनो भगवान् नारदश्च द्वैपायनो भगवान् नारदश्च द्वैपायनो भगवान् नारदश्च अन्ये च देवर्षि ब्रह्मर्षिवर्या अन्ये च देवर्षि ब्रह्मर्षिवर्या अन्ये च देवर्षि ब्रह्मर्षिवर्या राजर्षिवर्या अरुणादयश्च राजर्षिवर्या अरुणादयश्च राजर्षिवर्या अरुणादयश्च नानार्षेयप्रवरान् समेतान् नानार्षेयप्रवरान् समेतान् नानार्षेयप्रवरान् समेतान् अभ्यर्च्य राजा शिरसा ववन्दे अभ्यर्च्य राजा शिरसा ववन्दे अभ्यर्च्य राजा शिरसा ववन्दे सुकोपविष्टेष्वततेषु भूयः सुकोपविष्टेष्वततेषु भूयः सुकोपविष्टेष्वततेषु भूयः कृतप्रणामः स्वचिकीर्षितं यत् कृतप्रणामः स्वचिकीर्षितं यत् कृतप्रणामः स्वचिकीर्षितं यत् विज्ञापयामास विविक्तचेता विज्ञापयामास विविक्तचेता विज्ञापयामास विविक्तचेता उपस्थितोऽग्रे अभिगृहीतपाणिः उपस्थितोऽग्रे अभिगृहीतपाणिः उपस्थितोऽग्रे अभिगृहीतपाणिः राजोवाच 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 अहो वयम् धन्यतमा नृपाणाम् अहो वयम् धन्यतमा नृपाणाम् अहो वयम् धन्यतमा नृपाणाम् महत्तमानुग्रहणीयशीलाः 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 राज्ञाम् कुलम् ब्राह्मणपादशौचात् राज्ञाम् कुलम् ब्राह्मणपादशौचात् राज्ञाम् कुलम् ब्राह्मणपादशौचात् दूराद्विसृष्टम् बदगर्ह्यकर्म दूराद्विसृष्टम् बदगर्ह्यकर्म दूराद्विसृष्टम् बदगर्ह्यकर्म तस्यैव मेघस्य परावरेशो
तस्यैव मेघस्य परावरेशो तस्यैव मेघस्य परावरेशो व्यासक्तचित्तस्य गृहेष्वभीक्ष्णम् व्यासक्तचित्तस्य गृहेष्वभीक्ष्णम् व्यासक्तचित्तस्य गृहेष्वभीक्ष्णम् निर्वेदमूलो द्विजशापरूपो निर्वेदमूलो द्विजशापरूपो निर्वेदमूलो द्विजशापरूपो यत्र प्रसक्तो भयमाशु दत्ते यत्र प्रसक्तो भयमाशु दत्ते यत्र प्रसक्तो भयमाशु दत्ते तम्मोपयातं प्रतियन्तु विप्र तम्मोपयातं प्रतियन्तु विप्र तम्मोपयातं प्रतियन्तु विप्र गंगा च देवी धृतचित्तमीशे गंगा च देवी धृतचित्तमीशे गंगा च देवी धृतचित्तमीशे द्विजोपसृष्टः कुहकस्तक्षको वा द्विजोपसृष्टः कुहकस्तक्षको वा द्विजोपसृष्टः कुहकस्तक्षको वा दशत्वलं गायत विष्णुगाताः दशत्वलं गायत विष्णुगाताः दशत्वलं गायत विष्णुगाताः पुनश्च भूयाद्भगवत्यनन्ते पुनश्च भूयाद्भगवत्यनन्ते पुनश्च भूयाद्भगवत्यनन्ते रतिः प्रसङ्गश्च तदाश्रयेषु रतिः प्रसङ्गश्च तदाश्रयेषु रतिः प्रसङ्गश्च तदाश्रयेषु महत्सु याम् उपयामि सृष्टिम् महत्सु याम् उपयामि सृष्टिम् महत्सु याम् उपयामि सृष्टिम् मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः मैत्र्यस्तु सर्वत्र नमो द्विजेभ्यः इति स्म राजाध्यवसाययुक्तः इति स्म राजाध्यवसाययुक्तः इति स्म राजाध्यवसाययुक्तः प्राचीनमूलेषु कुशेषु धीरः प्राचीनमूलेषु कुशेषु धीरः प्राचीनमूलेषु कुशेषु धीरः उदङ्मुखो दक्षिणकूल आस्ते उदङ्मुखो दक्षिणकूल आस्ते उदङ्मुखो दक्षिणकूल आस्ते समुद्रपत्न्याः स्वसुतन्यस्तभारः समुद्रपत्न्याः स्वसुतन्यस्तभारः समुद्रपत्न्याः स्वसुतन्यस्तभारः एवं च तस्मिन् नरदेवदेवे एवं च तस्मिन् नरदेवदेवे एवं च तस्मिन् नरदेवदेवे प्रायोपविष्टे दिवि देवसङ्घाः प्रायोपविष्टे दिवि देवसङ्घाः प्रायोपविष्टे दिवि देवसङ्घाः प्रशस्य भूमौ व्यकिरन् प्रसूनैः प्रशस्य भूमौ व्यकिरन् प्रसूनैः प्रशस्य भूमौ व्यकिरन् प्रसूनैः मुदा मुहुः दुन्दुभयश्च नेदुः मुदा मुहुः दुन्दुभयश्च नेदुः मुदा मुहुः दुन्दुभयश्च नेदुः महर्षयो वै समुपागताये महर्षयो वै समुपागताये महर्षयो वै समुपागताये प्रशस्य साद्वित्यनुमोदमानाः प्रशस्य साद्वित्यनुमोदमानाः प्रशस्य साद्वित्यनुमोदमानाः ऊचुः प्रजानुग्रहशीलसारा ऊचुः प्रजानुग्रहशीलसारा ऊचुः प्रजानुग्रहशीलसारा यदुत्तमश्लोकगुणाभिरूपम् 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 न वा इदम् राजर्षिवर्यचित्रम् न वा इदम् राजर्षिवर्यचित्रम् न वा इदम् राजर्षिवर्यचित्रम् भवत्सु कृष्णम् समनुव्रतेषु भवत्सु कृष्णम् समनुव्रतेषु भवत्सु कृष्णम् समनुव्रतेषु ये ध्यासनम् राजकिरीटजुष्टम् ये ध्यासनम् राजकिरीटजुष्टम् ये ध्यासनम् राजकिरीटजुष्टम्
सद्यो जहुः भगवत्पार्श्वकामाः सद्यो जहुः भगवत्पार्श्वकामाः सद्यो जहुः भगवत्पार्श्वकामाः सर्वे वयं तावदिहास्महेद्य सर्वे वयं तावदिहास्महेद्य सर्वे वयं तावदिहास्महेद्य कलेवरं यावदसौ विहाय कलेवरं यावदसौ विहाय कलेवरं यावदसौ विहाय लोकं परं विरजस्कं विशोकं लोकं परं विरजस्कं विशोकं लोकं परं विरजस्कं विशोकं यास्यत्ययं भागवतप्रधानः यास्यत्ययं भागवतप्रधानः यास्यत्ययं भागवतप्रधानः आश्रुत्य तदृषिगणवचः परीक्षित आश्रुत्य तदृषिगणवचः परीक्षित आश्रुत्य तदृषिगणवचः परीक्षित समं मधुच्युत् गुरुचाव्यलीकम् समं मधुच्युत् गुरुचाव्यलीकम् समं मधुच्युत् गुरुचाव्यलीकम् आभाषतैनान् अभिनन्द्ययुक्तान् आभाषतैनान् अभिनन्द्ययुक्तान् आभाषतैनान् अभिनन्द्ययुक्तान् शुश्रूषमाणः चरितानि विष्णोः शुश्रूषमाणः चरितानि विष्णोः शुश्रूषमाणः चरितानि विष्णोः समागता सर्वत एव सर्वे समागता सर्वत एव सर्वे समागता सर्वत एव सर्वे वेदा यथा मूर्तिधरास्त्रिपृष्ठे वेदा यथा मूर्तिधरास्त्रिपृष्ठे वेदा यथा मूर्तिधरास्त्रिपृष्ठे नेहाथवामुत्र च कश्चनार्थ नेहाथवामुत्र च कश्चनार्थ नेहाथवामुत्र च कश्चनार्थ ऋते परानुग्रहम् आत्मशीलम् ऋते परानुग्रहम् आत्मशीलम् ऋते परानुग्रहम् आत्मशीलम् ततश्च वः पृच्छ्यमिमम् विपृच्छे ततश्च वः पृच्छ्यमिमम् विपृच्छे ततश्च वः पृच्छ्यमिमम् विपृच्छे विश्रभ्य विप्रा इति कृत्यतायाम् विश्रभ्य विप्रा इति कृत्यतायाम् विश्रभ्य विप्रा इति कृत्यतायाम् सर्वात्मना म्रियमाणैश्च कृत्यम् सर्वात्मना म्रियमाणैश्च कृत्यम् सर्वात्मना म्रियमाणैश्च कृत्यम् शुद्धं च तत्रामृषताभियुक्ताः शुद्धं च तत्रामृषताभियुक्ताः शुद्धं च तत्रामृषताभियुक्ताः तत्राभवद्भगवान् व्यासपुत्रो तत्राभवद्भगवान् व्यासपुत्रो तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया गामटमानोऽनपेक्षः यदृच्छया गामटमानोऽनपेक्षः यदृच्छया गामटमानोऽनपेक्षः अलक्ष्यलिङ्गो निजलाभतुष्टो अलक्ष्यलिङ्गो निजलाभतुष्टो अलक्ष्यलिङ्गो निजलाभतुष्टो वृतश्च बालैरवधूतवेषः वृतश्च बालैरवधूतवेषः वृतश्च बालैरवधूतवेषः तं द्व्यष्टवर्षं सुकुमारपाद तं द्व्यष्टवर्षं सुकुमारपाद तं द्व्यष्टवर्षं सुकुमारपाद करोरुबाह्वं सकपोलगात्रम् करोरुबाह्वं सकपोलगात्रम् करोरुबाह्वं सकपोलगात्रम् चार्वायताक्षोन्नसतुल्यकर्ण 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 सुब्रह्वाननं कम्बुसुजातकण्ठम् सुब्रह्वाननं कम्बुसुजातकण्ठम् सुब्रह्वाननं कम्बुसुजातकण्ठम् निगूढजत्रुं पृथुतुङ्गवक्षसम् निगूढजत्रुं पृथुतुङ्गवक्षसम् निगूढजत्रुं पृथुतुङ्गवक्षसम् आवर्तनाभिं वलिवल्गूदरं च
आवर्तनाभिं वलिवल्गूदरं च आवर्तनाभिं वलिवल्गूदरं च दिगम्बरं वक्त्रविकीर्णकेशं दिगम्बरं वक्त्रविकीर्णकेशं दिगम्बरं वक्त्रविकीर्णकेशं प्रलम्बबाहुं स्वमरोत्तमाभं प्रलम्बबाहुं स्वमरोत्तमाभं प्रलम्बबाहुं स्वमरोत्तमाभं श्यामं सदा पीच्य वयोङ्गलक्ष्म्या श्यामं सदा पीच्य वयोङ्गलक्ष्म्या श्यामं सदा पीच्य वयोङ्गलक्ष्म्या स्त्रीणां मनोज्ञं रुचिरस्मितेन स्त्रीणां मनोज्ञं रुचिरस्मितेन स्त्रीणां मनोज्ञं रुचिरस्मितेन प्रत्युत्थितास्ते मुनयः स्वासनेभ्यः प्रत्युत्थितास्ते मुनयः स्वासनेभ्यः प्रत्युत्थितास्ते मुनयः स्वासनेभ्यः तल्लक्षणज्ञापि गूढवर्चसम् तल्लक्षणज्ञापि गूढवर्चसम् तल्लक्षणज्ञापि गूढवर्चसम् स विष्णुरातो अधितया आगताय स विष्णुरातो अधितया आगताय स विष्णुरातो अधितया आगताय तस्मै सपर्यां शिरसा जहार तस्मै सपर्यां शिरसा जहार तस्मै सपर्यां शिरसा जहार ततो निवृत्ता ह्यबुधा स्त्रियोर्भका ततो निवृत्ता ह्यबुधा स्त्रियोर्भका ततो निवृत्ता ह्यबुधा स्त्रियोर्भका महासने सोपविवेश पूजितः महासने सोपविवेश पूजितः महासने सोपविवेश पूजितः स संवृतस्तत्र महान् महीयसाम् स संवृतस्तत्र महान् महीयसाम् स संवृतस्तत्र महान् महीयसाम् ब्रह्मर्षिराजर्षिदेवर्षिसङ्घैः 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 व्यरोचतालं भगवान् यथेन्दुः व्यरोचतालं भगवान् यथेन्दुः व्यरोचतालं भगवान् यथेन्दुः ग्रहर्क्षतारानिकरैः परीतः ग्रहर्क्षतारानिकरैः परीतः ग्रहर्क्षतारानिकरैः परीतः प्रशान्तमासीनमकुण्ठमेधसम् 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 मुनिं नृपो भागवतोऽभ्युपेत्य मुनिं नृपो भागवतोऽभ्युपेत्य मुनिं नृपो भागवतोऽभ्युपेत्य प्रणम्य मूर्ध्नावहितः कृताञ्जलिः प्रणम्य मूर्ध्नावहितः कृताञ्जलिः प्रणम्य मूर्ध्नावहितः कृताञ्जलिः नत्वा गिरा सूनृदयान्वपृच्छत् नत्वा गिरा सूनृदयान्वपृच्छत् नत्वा गिरा सूनृदयान्वपृच्छत् परीक्षिदुवाच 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 अहो अद्य वयं ब्रह्मन् अहो अद्य वयं ब्रह्मन् अहो अद्य वयं ब्रह्मन् सत्सेव्याः क्षत्रबन्धवः सत्सेव्याः क्षत्रबन्धवः सत्सेव्याः क्षत्रबन्धवः कृपयातिथिरूपेण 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 भवद्विस्तीर्तकाः कृताः भवद्विस्तीर्तकाः कृताः भवद्विस्तीर्तकाः कृताः येषां संस्मरणात् पुंसाम् येषां संस्मरणात् पुंसाम् येषां संस्मरणात् पुंसाम् सद्यः शुध्यन्ति वैगृहाः सद्यः शुध्यन्ति वैगृहाः सद्यः शुध्यन्ति वैगृहाः किं पुनर्दर्शनस्पर्श किं पुनर्दर्शनस्पर्श किं पुनर्दर्शनस्पर्श पादशौचासनादिभिः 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 सान्निध्यात्ते महायोगिन् सान्निध्यात्ते महायोगिन् सान्निध्यात्ते महायोगिन्
पातकानि महान्त्यपि पातकानि महान्त्यपि पातकानि महान्त्यपि सद्यो नश्यन्ति वै पुंसाम् सद्यो नश्यन्ति वै पुंसाम् सद्यो नश्यन्ति वै पुंसाम् विष्णोरिव सुरेतराः विष्णोरिव सुरेतराः विष्णोरिव सुरेतराः अपि मे भगवान् प्रीतः अपि मे भगवान् प्रीतः अपि मे भगवान् प्रीतः कृष्णः पाण्डुसुतप्रियः कृष्णः पाण्डुसुतप्रियः कृष्णः पाण्डुसुतप्रियः पैतृश्वसेय प्रीत्यर्थम् पैतृश्वसेय प्रीत्यर्थम् पैतृश्वसेय प्रीत्यर्थम् तद्गोत्रस्यात्तबान्धवः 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 अन्यथा ते व्यक्तगतेः अन्यथा ते व्यक्तगतेः अन्यथा ते व्यक्तगतेः दर्शनं नः कथं नृणाम् दर्शनं नः कथं नृणाम् दर्शनं नः कथं नृणाम् नितराम् म्रियमाणानाम् नितराम् म्रियमाणानाम् नितराम् म्रियमाणानाम् संसिद्धस्य वनीयसः संसिद्धस्य वनीयसः संसिद्धस्य वनीयसः अतः पृच्छामि संसिद्धिम् अतः पृच्छामि संसिद्धिम् अतः पृच्छामि संसिद्धिम् योगिनाम् परमम् गुरुम् योगिनाम् परमम् गुरुम् योगिनाम् परमम् गुरुम् पुरुषस्येह यत्कार्यम् पुरुषस्येह यत्कार्यम् पुरुषस्येह यत्कार्यम् म्रियमाणस्य सर्वथा म्रियमाणस्य सर्वथा म्रियमाणस्य सर्वथा यच्छ्रोतव्यम् अथो जप्यम् यच्छ्रोतव्यम् अथो जप्यम् यच्छ्रोतव्यम् अथो जप्यम् यत्कर्तव्यम् नृभिः प्रभो यत्कर्तव्यम् नृभिः प्रभो यत्कर्तव्यम् नृभिः प्रभो स्मर्तव्यम् भजनीयम् वा स्मर्तव्यम् भजनीयम् वा स्मर्तव्यम् भजनीयम् वा ब्रूहि यद्वा विपर्ययम् ब्रूहि यद्वा विपर्ययम् ब्रूहि यद्वा विपर्ययम् नूनम् भगवतो ब्रह्मन् नूनम् भगवतो ब्रह्मन् नूनम् भगवतो ब्रह्मन् गृहेषु गृहमेधिनाम् गृहेषु गृहमेधिनाम् गृहेषु गृहमेधिनाम् न लक्ष्यते ह्यवस्थानम् न लक्ष्यते ह्यवस्थानम् न लक्ष्यते ह्यवस्थानम् अपि गोदोहनम् क्वचित् अपि गोदोहनम् क्वचित् अपि गोदोहनम् क्वचित् सूत उवाच सूत उवाच सूत उवाच एवमाभाषितः पृष्टः एवमाभाषितः पृष्टः एवमाभाषितः पृष्टः स राज्ञा श्लक्ष्णया गिरा स राज्ञा श्लक्ष्णया गिरा स राज्ञा श्लक्ष्णया गिरा प्रत्यभाषत धर्मज्ञो प्रत्यभाषत धर्मज्ञो प्रत्यभाषत धर्मज्ञो भगवान् बादरायणिः भगवान् बादरायणिः भगवान् बादरायणिः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्याम् पारमहंस्याम् संहितायाम् प्रथमस्कन्धे 19 श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणम् गोविन्द गोविन्द सद्गुरुनाथ महाराज की जय।